दशमस्कन्धः अथैकोननवतितमोऽध्यायः 89th chapter from sloka 22. Sri Shuka uvacha एकदा द्वारवत्यां तु विप्रपत्न्या कुमारकः मातमात्रो भुवं स्पृष्ट्वा ममार किल भारत विप्रो गृहीत्वा मृतकं राजद्वार्युपधाय सः इदं प्रोवाच विलपन्नातुरो दीनमानसः ब्रह्मद्विषश्शतधियो लुब्धस्य विषयात्मनः पत्रबन्धो कर्मदोषात् पञ्चत्वं मे गतोर्भकः विहारं नृपतिं दुःशीलमजितेन्द्रियम् भजन्त्यः सीदन्ति दरिद्रा नित्यदुःखिताः एवं द्वितीयं विप्रश्यं तु एवमेव च स नृपद्वारितां गाथां समगायत ताम् अर्जुन उपश्रुत्य कश्चित् परे नवमे बाले ब्राह्मणं समभाषत ब्रह्मण्यसे इह नास्ति धनुर्धरः राजन्यबन्धुरेते वै ब्राह्मणा सत्र आसते
दारात्मजा पृक्ता यत्र शोचन्ति ब्राह्मणाः देवैराजन्यवेषेण नटा जीवन्त्यसुम्भराः अहं प्रजावामघवन् रक्षिष्ये दीनयोरिह अनिस्तीर्णप्रतिज्ञोऽग्निं प्रवेक्ष्ये हतकल्मषः ब्राह्मण उवाच संकर्षणो वासुदेवः प्रद्युम्नो धन्विनाम्बरः अनिरुद्धो प्रतिरथो न त्रातुं शक्नुवन्ति यत् तत्कथं नु भवान् कर्म दुष्करं जगदीश्वरैः चिकीर्षसि त्वं बालिष्या तन्न श्रद्धत्महे वयम् अर्जुन उवाच नाहं संकर्षणो ब्रह्मण्ण कृष्णः कार्ष्णिरेव च अहं वा अर्जुनो नाम गाण्डीवं यस्य वै धनुः मावमं स्तामम ब्रह्मण्ण वीर्यं त्रयम्बकतोषणम् मृत्युं विजित्य प्रधने आनेष्येते प्रजां प्रभो एवं विश्रम्बितो विप्रः फाल्गुनेन परन्तप स्वगृहं प्रीतः पार्थवीर्यं निशामयन्
प्रसूतिकाल आसन्ने भार्याया द्विजसत्तमः पाहि पाहि प्रजामृत्योः इत्याहार्जुनमातुरः उपस्पृश्य शुच्यम्बो नमस्कृत्य महेश्वरम् दिव्यानि अस्त्राणि संस्मृत्य सज्जं गाण्डीवमाददे न्यरुणत्सूतिकागारं शरीरनादास्त्रयोजितैः ऊर्ध्वमदः पार्थः चकार शरपञ्जरम् ततः कुमारः सञ्जातो विप्रपत्न्या रुदन्मुहुः तद्यो दर्शनमापेदे स शरीरो विहाय सा तदाह विप्रो विजयं विनिन्दन् कृष्णसन्निधौ मौढ्यं पश्यत मे योऽहं श्रद्धते क्लीबकत्तनम् न प्रद्युम्नो नानिरुद्धो न रामः तस्य शेकुः परित्रातुं कोऽन्यस्तदवितेश्वरः दिगर्जुनं वृषावादं दिगात्मश्लाघिनो धनुः रूपोपसिष्टं यो मौढ्यादानि नीशति दुर्मतिः एवं शपति विप्रर्षो विद्यामास्थाय फाल्गुनः तयो संयमनीमाशु यत्रास्ते भगवान् यमः
चक्षाणः तद ऐन्द्रियं मगात् पुरीम् आग्नेयीं नैऋतीं सौम्या वायव्यां वारुणीमथ नाकपृष्ठं दिष्ट्यानि अन्यान्युदायुधः ततो लब्धद्विजसुतः यनिस्तीर्णः प्रतिश्रुतः अग्निं विविक्षु कृष्णेन प्रत्युक्तः प्रतिवेदत दर्शये द्विजसूनुते मामज्ञात्मानमात्मना एतेन कीर्तिं विमला मनुष्या स्थापयिष्यन्ति इति सम्भाष्य भगवान् अर्जुनेन सहेश्वरः दिव्यं स्वरथमास्ताय प्रतीचीं दिशमाविशत् सप्तद्वीपान् सप्त सिन्धून् सप्त सप्तगिरीनथ लोकालोकं तथातीत्य विवेशसु महत्तमः तत्राश्वाशैभ्य सुग्रीवः पुष्पबलाहकाः तमसि भ्रष्टगतयो बभूवुर्भरतर्षभ तान् दृष्ट्वा भगवान् कृष्णः महायोगीश्वरेश्वरः सहस्रादित्य संकाशं स्वचक्रं प्राहिणोत्पुरः
శ్రీహరయే నమః. స్మరణం